श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुंदरकांडे चतुर्दशः सर्गः। समुहूर्तमिव ध्यात्वा मनसा चाधिगम्यताम् अवप्लुतो महातेजः प्राकारं तस्य वेश्मनः। सतु संहृष्ट सर्वांगः प्राकारस्थो महाकपिः पुष्पिताग्रान् वसन्तादौ ददर्श विविधान् द्रुमान् सालान् अशोकान् भव्यांश्च चम्पकांश्च सुपुष्पितान् उद्दालकान् नागवृक्षान् चूतान् कपिमुखानपि अथाम्रवणसञ्छन्नान् लताशतसमावृतान् ज्यामुक्त इव नाराचः पुप्लुवे वृक्षवाटिकाम् सप्रविश्य विचित्रां तां विहगैरभिनादितां राजतैः काञ्चनैश्चैव पादपैः सर्वतो वृताम् विहगैर्मृगसङ्घैश्च विचित्रां चित्रकाननाम् उदितादित्यसङ्काशां ददर्श हनुमान् कपिः वृतां नानाविधैर्वृक्षैः पुष्पोपगफलोपगैः कोकिलैः भृङ्गराजैश्च मत्तैर्नित्यनिषेवितां प्रहृष्टमनुजे काले मृगपक्षिसमाकुले मत्तबर्हिणसङ्घुष्टां नानाद्विजगणायुतां मार्गमाणो वरारोहां राजपुत्रीमनिन्दितां सुखप्रसुप्तान् विहगान् बोधयामास वानरः उत्पतद्भिः विजगणैः पक्षैः सालाः समाहताः अनेकवर्णाः विविधाः मुमुचुः पुष्पवृष्टयः पुष्पावकीर्णशुशुभे हनुमान् मारुतात्मजः अशोकवनिकामध्ये यथा पुष्पमयो गिरिः दिशः सर्वाः प्रधावन्तं वृक्षषण्डगतं कपिं दृष्ट्वा सर्वाणि भूतानि वसन्त इति मे निरे वृक्षेभ्यः पतितैः पुष्पैः अवकीर्णा पृथग्विधैः रराज वसुधा तत्र प्रमदेव विभूषिता तरस्विनाते तरवः तरसाभिप्रकम्पिताः कुसुमानि विचित्राणि ससृजुः कपिना तदा निर्धूतपत्रशिखराः शीर्णपुष्पफलाद्रुमाः निक्षिप्तवस्त्राभरणाः धूर्ता इव पराजिताः हनुमता वेगवता कम्पितास्तेन गोत्तमाः पुष्पपर्णफलान्यासु मुमुचुः पुष्पशालिनः विहङ्गसङ्घैः हीनास्ते स्कन्धमात्राश्रयाद्रुमाः बभूवुः अगमाः सर्वे मारुतेनेव निर्धूताः निर्धूतकेशी युवतिः यथा मृदितवर्णका निष्पीतशुभदन्तोष्टि नखैः दन्तैश्च विक्षता तथा लाङ्गूलहस्तैश्च चरणाभ्याञ्च मर्दिता बभूवाशोकवनिका प्रभग्नवरपादपा महालतानां दामानि व्यधमत्तरसा कपिः यथा प्रावृषि विन्ध्यस्य
मेघजालानि मारुतः सतत्र मणिभूमिश्च राजतीश्च मनोरमाः तथा काञ्चनभूमिश्च ददर्श विचरन् कपिः वापीश्च विविधाकाराः पूर्णाः परमवारिणा महार्हैः मणिसोपानैः उपपन्नास्ततस्ततः मुक्ता प्रवालसिकताः स्फाटिकान्तरकुटिमाः काञ्चनैस्तरुभिः चित्रैः तीरजैः उपशोभिताः फुल्लपद्मोत्पलवनाः चक्रवाकोपकूजिताः नत्यूहरुतसङ्घुष्टाः हंससारसनादिताः दीर्घाभिः द्रुमयुक्ताभिः सरिद्भिश्च समन्ततः अमृतोपमतो याभिः शिवाभिः उपसंस्कृताः लताशतैरवतताः सन्तानकुसुमावृताः नानागुल्मावृतघनाः करवीरकृतान्तराः ततोऽम्बुधरसङ्काशं प्रवृद्धशिखरं गिरिं विचित्रकूटं कोटैश्च सर्वतः परिवारितम् शिलागृहैरवततं नानावृक्षैः समावृतं ददर्श हरिशार्दूलो रम्यं जगति पर्वतम् ददर्श च नगात्तस्मात् नदीं निपतितां कपिः अङ्कादिव समुत्पत्य प्रियस्य पतितां प्रियां जले निपतिताग्रैश्च पादपैरुपशोभितां वार्यमाणामिव क्रुद्धां प्रमदां प्रियबन्धुभिः पुनरावृत्ततो याञ्च ददर्श स महाकपिः प्रसन्नामिव कान्तस्य कान्तां पुनरुपस्थिताम् तस्यादूरात् सपद्मिन्यः नानाद्विजगणायुताः ददर्श हरिशार्दूलः हनुमान् मारुतात्मजः कृत्रिमां दीर्घिकां चापि पूर्णां सीतेन वारिणा मणिप्रवरसोपानां मुक्तासिकतशोभितां विविधैः मृगसङ्घैश्च विचित्रां चित्रकाननां प्रासादैः सुमहद्भिश्च निर्मितैः विश्वकर्मणा काननैः कृत्रिमैश्चापि सर्वतः समलङ्कृतां ये केचित् पादपास्तत्र पुष्पोपगफलोपगाः सच्छत्राः सवितर्दीकाः सर्वे सौवर्णवेदिकाः लताप्रतानैर्बहुभिः पर्णैश्च बहुभिर्वृताम् काञ्चनीं शिंसुपामेकां ददर्श हर्योधपः वृतां हेममयीभिस्तु वेदिकाभिः समन्ततः सोपश्यद्भूमिभागांश्च नगप्रश्रवणानि च सुवर्णवृक्षानपरान् ददर्श शिखिसन्निभान् तेषां द्रुमाणां प्रभया मेरोरिव दिवाकरः अमन्यत तदा वीरः काञ्चनोऽस्मीति वानरः तां काञ्चनैस्तरुगणैः मारुतेन च वीजितां किङ्किणीशतनिर्घोषां दृष्ट्वा विस्मयमागमत् सपुष्पिताग्रां रुचिरां तरुणाङ्कुरपल्लवां तामारुह्य महाबाहुः शिंसुपां पर्णसंवृताम्
इतो द्रक्ष्यामि वैदेहीं रामदर्शनलालसाम् इतश्चेतश्च दुःखार्तां संपतन्तीं यदृच्छया। अशोकवनिकाचेयं दृढं रम्या दुरात्मनः चम्पकैः चन्दनैश्चापि वकुलैश्च विभूषिता। इयं च नलिनी रम्या द्विजसङ्घनिषेविता इमां सा राममहिषी नूनमेष्यति जानकी। सा रामा राममहिषी राघवस्य प्रिया सती वनसञ्चारकुशला ध्रुवमेष्यति जानकी। अथवा मृगशाबाक्षी वनस्यास्य विचक्षणा वनमेष्यति सार्येह रामचिन्तानुकर्षिता। रामशोकाभिसन्तप्ता सा देवी वामलोचना वनवासे रता नित्यं येष्यते वनचारिणी। वने चराणां सततं नूनं स्पृहयते पुरा रामस्य दयिता भार्या जनकस्य सुता सती। सन्ध्याकालमनाश्यामा ध्रुवमेष्यति जानकी। नदीं चे मां शिवजलां सन्ध्यार्थे वरवर्णिनी। तस्याश्चाप्यनुरूपेयं अशोकवनिकाशुभा शुभाया पार्थिवेन्द्रस्य पत्नी रामस्य सम्मता। यदि जीवति सा देवी ताराधिपनिभानना आगमिष्यति सावस्यम् इमां शिवजलां नदी। एवं तु मत्वा हनुमान् महात्मा प्रतीक्षमाणो मनुजेन्द्रपत्नीम् अवेक्षमाणश्च ददर्श सर्वं सुपुष्पिते पर्णघने निलीनः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुंदरकांडे चतुर्दशः सर्गः सम्पूर्णः।